ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। पर्व संग्रह पर्व द्वितीयोऽध्यायः। ऋषय ऊचुः समन्तपञ्चकामिति यदुक्तं सूतनन्दन। एतत् सर्वं यथा तत्त्वं श्रोतुमिच्छामहे वयम्। शौतिरुवाच शृणुध्वं भो विप्रा ब्रुवतश्च कथाः शुभाः। समन्तपञ्चकाख्यं च श्रोतुमर्हत सत्तमाः। त्रेता द्वापरयोः सन्धौ रामः शस्त्रभृताम्बरः। असकृत् पार्थिवं क्षत्रं जघानामर्षचोदितः। ससर्वं क्षत्रमुत्साद्य स्ववीर्याणलघुतिः। समन्तपञ्चके पञ्चचकार रौधिरान् हृदान्। शतेषु रुधिराम्भः सुहृदेषु क्रोधमूर्छितः। पितॄन् सन्तर्पयामास रुधिरेणेति नः श्रुतम्। अथर्चिकादयो अभ्येत्य पितरो रामं ब्रुवन्। राम राम महाभाग प्रीताः स्म तव भार्गव। अनया पितृभक्त्या च विक्रमेण तव प्रभो। वरं वृणीष्व भद्रं ते यमिच्छसि महाद्युते। रामोवाच यदि मे पितरः प्रीतो यदनुग्रहता मयि। यच्च रोषाभिभूतेन छत्रमुत्सादितं मया। अतश्च पापान्मुञ्चेऽहमेष मे प्रार्थितो वरः। हृदाश्च तीर्थभूता मे भवेयुर्भुवि विश्रुताः। एवं भविष्यतीत्येवं पितरस्तमथा ब्रुवन्। तं क्षमस्वेति निशिशिधुस्ततः शबीररामः। तेषां समीपे यो देशो हृदानां रुधिराम्भसाम्। समन्तपञ्चकामिति पुण्यं तत्परिकीर्तितम्। येन लिङ्गेन यो देशो युक्तः समुपलक्ष्यते। तेनैव नाम्ना तं देशं वाच्यमाहुर्मनीषिणः। अन्तरे चैव सम्प्राप्ते कलिद्वापरयोरभूत्। समन्तपञ्चके युद्धं कुरु पाण्डवसेनयोः। तस्मिन् परमधर्मिष्ठे देशे भूदोषवर्जिते। अष्टादशसमाजग्मुरक्षौहिण्यो युयुत्सया। समेत्य तं द्विजास्ताश्च तत्रैव निधनं गताः। एतन्नामाभिनिर्वृत्यं तस्य देशस्य वै द्विजाः। पुण्यश्च रमणीयस्य स देशो वः प्रकीर्तितः। तदेतत्कथितं सर्वं मया ब्राह्मणसत्तमाः। यथा देशः स विख्यातस्त्रिषु
प्रख्यातस्त्रिषु लोकेषु सुव्रताः ऋषय ऊचुः अक्षौहिण्य इति प्रोक्तं यत्त्वया सूतनन्दन एतदिच्छामहे श्रोतुं सर्वमेव यथा तथम् अक्षौहिण्या परिमाणं नराश्वरथदन्तिनां यथावच्चैव नो ब्रूहि सर्वं हि विदितं तव। सौतिरुवाच एको रथो गजश्चैको नराः पञ्चपदातयः त्रयश्च तुरगास्तज्ञै पत्तिरित्यभिधीयते पत्तिं तु त्रिगुणामेतामाहुसेनामुखं बुधाः त्रीणि सेनामुखान्येको गुल्म इत्यभिधीयते त्रयो गुल्मा गणो वाहिनी तु गणास्त्रयः स्मृतास्तिस्रस्तु वाहिन्यः प्रतनेति विचक्षणैः चमूस्तु प्रतनास्तिस्नास्तिस्त्रस्तिस्त्रश्च चम्बस्त्वनीकिनी अनीकिनीं दशगुणां प्राहुरक्षौहिणीं बुधाः अक्षौहिण्या प्रसङ्ख्याता रथानां द्विजसत्तमाः संख्यागणिततत्त्वज्ञैः सहस्राण्यैकविंशतिः शतान्युपरि चैवाष्टौ तथा भूयश्च सप्ततिः गजानां च परिमाणमेतदेव विनिर्दिशेत् ज्ञेयं सत्सहस्रं तु सहस्राणि नवैव तु नराणामपि पञ्चाशच्छतानि त्रीणि चानघाः पञ्चषष्टिसहस्राणि तथा श्वानां शतानि च दशोत्तराणि षट्प्राहुर्यथावधिः संख्यया एतामक्षौहिणीं प्राहुः संख्यातत्त्वविदो जनाः यां वः कथितवानस्मि विस्तरेण तपोधनाः एतया संख्यया ह्यासन् कुरु पाण्डवसेनयोः अक्षौहिण्यो द्विजश्रेष्ठाः पिण्डिताष्टादशैव तु समेतास्तत्र वैदेशे तत्रैव निधनं गताः कौरवान् कारणं कृत्वा कालेनाद्भुतकर्मणा आहानि युयुधे भीष्मो दशैव परमास्त्रवित् आहानि पञ्चद्रोणस्तुररक्ष कुरु वाहिनीम् अहनि युयुधे द्वे तु कर्णः परबलार्दनः शल्यो अर्धदिवसं चैव गदायुद्धमतः परम् तस्यैव दिवसस्यान्ते द्रोणिहार्दिक्यगौतमाः प्रसुप्तं निशि विश्वस्तं जघ्नुर्युधिष्ठिरं बलं यत्तु शौनकसत्रे ते भारताख्यानमुत्तमम् जनमेजयस्य तत्सत्रे व्यासशिष्येण धीमता
कथितं विस्तरार्थं च यशो वीर्यं महीक्षिताम् पौष्यं तत्र च पौलोममास्तिकं चादितः स्मृतम् विचित्रार्थपदाख्यानमेकसमयान्वितम् प्रतिपन्नं नरैः प्राज्ञैर्वैराग्यमिव मोक्षिभिः आत्मेव वेदितव्येषु प्रियेष्विव हि जीवितम् इतिहासः प्रधानार्थः श्रेष्ठः सर्वागमेष्वयम् अनाश्रित्येदमाख्यानं कथा भुवि न विद्यते आहारमनपाश्रित्य शरीरस्यैव धारणम् तदेतत् भारतं नाम कविभिस्तुपजीव्यते उदयप्रेप्सुभिर्भृत्यैरभिजात इवेश्वरः इतिहासोत्तमे यस्मिन्नर्पिता बुद्धिरुत्तमा स्वरव्यञ्जनयोः कृतस्नालोकवेदाश्रयेव वाक् तस्य प्रज्ञाविपन्नस्य विचित्रपदपर्वणः सूक्ष्मार्थन्याययुक्तस्य वेदार्थे भूषितस्य च भारतस्येतिहासस्य श्रूयतां पर्वसङ्ग्रहः पर्वानुक्रमणि पूर्वं द्वितीयः पर्वसङ्ग्रहः पौष्यं पौलोममास्तिकमादिरन् अंशावतारणम् ततः सम्भवपर्वोक्तमद्भुतं रोमहर्षणम् दाहोजतुग्रहस्यात्र हैडिम्बं पर्व चोच्यते ततो वक्वधः पर्व चैत्ररथं ततः स्वयंवरो देव्याः पाञ्चाल्याः पर्व चोच्यते क्षात्रधर्मेण निर्जित्य ततो वैवाहिकं स्मृतम् विदुरागमनं पर्व राज्यलम्भस्तथैव च अर्जुनस्य वनेवासः सुभद्राहरणं ततः सुभद्राहरणादूर्ध्वं गेयाहरणहारिका ततः खाण्डवदाहाख्यं तत्रैव मयदर्शनम् सभापर्व ततः प्रोक्तं मन्त्रपर्व ततः परम् जरासन्धवधः पर्व दिग्विजयं तथा पर्व दिग्विजयादूर्ध्वं राजसूयिकमुच्यते ततश्चार्घाभिहरणं शिशुपालवधस्ततः द्यूतपर्व ततः प्रोक्तमनुद्यूतमतः परम् तत आरण्यकं पर्व किर्मीरवध एव च अर्जुनस्याभिगमनं पर्व गेयमतः परम् ईश्वरार्जुनयोर्युद्धं पर्व कैरातसंगीतम् इन्द्रलोकाभिगमनं पर्व गेयमतः परम् नलोपाख्यानमपि च धार्मिकं करुणोदयम् तीर्थयात्रा ततः पर्व कुरुराजस्य धीमतः
जटासुरवधः पर्व यक्षयुद्धमतः परम् निवातकवचैर्युद्धं पर्व चाजगरं ततः मार्कण्डेयसमस्या च पर्वानन्तरमुच्यते संवादस्य ततः पर्व द्रौपदी सत्यभामयोः घोषयात्रा ततः पर्व सपनोद्भवं ततः व्रीहिद्रौणिकमाख्यानमैन्द्रदुम्नं तथैव च द्रौपदीहरणं पर्व जयद्रथविमोक्षणं पतिव्रताया माहात्म्यं सावित्र्याश्चैवमद्भुतं रामोपाख्यानमत्रैव पर्व गेयमतः परम् कुण्डलाहरणं पर्व ततः परमिहोच्यते आरणेयं ततः पर्व वैराटं तदनन्तरं पाण्डवानां प्रवेशस्य समयस्य च पालनम् कीचकानां वधः पर्व गोग्रहणं ततः अभिमन्युश्च वैराट्या पर्व वैवाहिकं स्मृतम् उद्योगपर्व विकेयमतूर्ध्वं महाद्भुतं ततः सञ्जययानाख्यं पर्वं गेयमतः परम् प्रजागरं तथा पर्व धृतराष्ट्रस्य चिन्तया पर्व सनत्सुजातं वै गुह्यमाध्यात्मदर्शनम् यानसन्धिस्ततः पर्व भगवद्ध्यानमेव च मातलीयमुपाख्यानं चरितं गालवस्य च सावित्रं वामदेव्यं च वैन्योपाख्यानमेव च जामदग्न्यमुपाख्यानं पर्वं षोडशराजिकम् सभाप्रवेशः कृष्णस्य विदुलापुत्रशासनम् उद्योगः सैन्यनिर्याणं विश्वोपाख्यानमेव च गेयं विवादपर्वात्र कर्णस्यापि महात्मनः निर्याणं च ततः पर्व कुरुपाण्डवसेनयोः रथातिरथसंख्या च पर्वोक्तं तदनन्तरम् उलूकदूतागमनं पर्वामर्षविवर्धनम् अम्बोपाख्यानमत्रैव पर्व गेयमतः परम् भीष्माभिषेचनं पर्व ततश्चाद्भुतमुच्यते जम्बूखण्डविनिर्माणं पर्वोक्तं तदनन्तरम् भूमिपर्व ततः प्रोक्तं द्वीपविस्तारकीर्तनं पर्वोक्तं भगवद्गीता पर्व भीष्मवधस्ततः द्रोणाभिषेचनं पर्व संसप्तकवधस्ततः अभिमन्युवधः पर्व प्रतिज्ञा पर्व चोच्यते जयद्रथवधः पर्व घटोत्कचवधस्ततः ततो द्रोणवधः पर्व विज्ञेयं लोमहर्षणम् मोक्षो नारायणास्त्रस्य पर्वानन्तरमुच्यते
कर्णपर्व ततो गेयं शल्यपर्व ततः परम् ह्रदप्रवेशनं पर्व गदायुद्धमतः परम् सारस्वतं ततः पर्व तीर्थवंशानुकीर्तनम् अत ऊर्ध्वं सुबीभत्सं पर्व सौप्तिकमुच्यते ऐशिकं पर्व चोत्तिष्ठ मत ऊर्ध्वं सुदारुणं जलप्रदानिकं पर्व स्त्रीविलापस्ततः परम् श्राद्धपर्व ततो गेयं कुरूणामौर्ध्वदेहिकं चार्वाकनिग्रह पर्व रक्षसो ब्रह्मरूपिणः आभिषेचनिकं पर्व धर्मराजस्य धीमतः प्रविभागो ग्रहाणां च पर्वोक्तं तदनन्तरम् शान्तिपर्व ततो यत्र धर्मराजधर्मानुशासनम् आपद्धर्मस्य पर्वोक्तं मोक्षधर्मस्ततः परम् सुखप्रश्नाभिगमनं ब्रह्मप्रश्नानुशासनम् प्रादुर्भावस्य दुर्वासः संवादश्चैव मायया ततः पर्व परिज्ञेयमानुशासनिकं परम् स्वर्गारोहणिकं चैव ततो भीष्मस्य धीमतः ततो अश्वमेधिकं पर्व सर्वपापप्रणाशनम् अनुगीता ततः पर्व गेयमध्यात्मवाचकम् पर्व चाश्रमवासाख्यं पुत्रदर्शनमेव च नारदागमनं पर्व ततः परमिहोच्यते मौसलं पर्व चोत्तिष्ठं ततो घोरं सुदारुणम् महाप्रस्थानिकं पर्व स्वर्गारोहणिकं ततः हरिवंशस्ततः पर्व पुराणं किल संगीतम् विष्णुपर्व शिशुश्चर्या विष्णोः कंसवधस्तथा भविष्यपर्व चाप्युक्तं खिलेष्वेवाद्भुतं महत् एतत् पर्व शतं पूर्णं व्यासेनोक्तं महात्मना यथावत्सूतपुत्रेण लोमहर्षणिना ततः उक्तानि नैमिषारण्ये पर्वाण्यष्टादशैव तु समासो भारतस्यायमन्त्रोक्तः पर्वसङ्ग्रहः पौष्यं पौलोममास्तिकमदिरं सावतारणम् सम्भवो जतुवेस्माख्यं हिडिम्बकयोर्वधः तथा चैत्ररथं देव्याः पाञ्चाल्याश्च स्वयंवरः क्षात्रधर्मेण निर्जित्य ततो वैवाहिकं स्मृतम् विदुरागमनं चैव राज्यलम्भस्तथैव च वनवासो अर्जुनस्यापि सुभद्राहरणं ततः
हरणाहरणं चैव दहनं खाण्डवस्य च मयस्य दर्शनं चैव आदिपर्वणि कथ्यते। पौषे पर्वणि माहात्म्यमुत्तङ्कस्योपवर्णितं पौलोमे भृगुवंशस्य विस्तारः परिकीर्तितः आस्तिके सर्वनागानां गरुडस्य च सम्भवः क्षीरोदमथनं चैव जन्मोच्चैस्रवसस्तथा यजतः सर्पसत्रेण राज्ञः परीक्षितस्य च कथेयमभिनिवृत्तः प्रवृत्तानां महात्मनां विविधाः सम्भवा राज्ञा मुक्ताः सम्भवपर्वणि अन्येषां चैव शूराणां वृषिर्द्वैपायनस्य च अंशावतरणं चात्र देवानां परिकीर्तितं दैत्यानां दानवानां च यक्षाणां च महोजसां नागानामथ सर्पाणां गन्धर्वाणां पतत्रिणाम् अन्येषां चैव भूतानां विविधानां समुद्भवः महर्षेराश्रमपदे कर्णवस्य च तपस्विनः शकुन्तलायां दुष्यन्तात् भरतश्चापि जग्गीवान् यस्य लोकेषु नाम्नेदं प्रथितं भारतं कुलम् वसूनां पुनरुत्पत्तिर्भागीरथ्यां महात्मनां शान्तनुर्वेश्य मणिगुणस्तेषां चारोहणं दिवि तेजोंशानां च सम्पातो भीष्मस्याप्यत्र सम्भवः राज्यान्निवर्तनं तस्य ब्रह्मचर्यव्रते स्थितिः प्रतिज्ञापालनं चैव रक्षा चित्राङ्गदस्य च हते चित्राङ्गदे चैव रक्षा भ्रातुर्वीयसः विचित्रवीर्यस्य तथा राज्ये सम्प्रतिपादनम् धर्मस्य नृषुः सम्भूतिरणि माण्डव्यशापजा कृष्णद्वैपायनश्चैव प्रसूतिर्वरदानजा धृतराष्ट्रस्य पाण्डोश्च पाण्डवानां च सम्भवः वारणावतयात्रायां मन्त्रो दुर्योधनस्य च कूटस्य धार्तराष्ट्रेण प्रेषणं पाण्डवान् प्रति हितोपदेशश्च पथि धर्मराजस्य धीमतः विदुरेण कृतो यत्र हितार्थं लेक्षभाषया विदुरस्य च वाक्येन सुरङ्गोपक्रमक्रिया निषाद्याः पञ्चपुत्रायाः सुप्ताया जतुविष्मणि पुरोचनस्य चात्रैव दहनं सम्प्रकीर्तितम् पाण्डवानां वने घोरे हिडिम्बायाश्च दर्शनम् तत्रैव च हिडिम्बस्य वधो भीमान्महाबलात् घटोत्कचस्य चोत्पत्तिरत्रैव परिकीर्तिता
महर्षिदर्शनं चैव व्यासस्यामिततेजसः तदाज्ञयैकचक्रायां ब्राह्मणस्य निवेशने अज्ञानचर्यया वासो यत्र तेषां प्रकीर्तितः वकस्य निधनं चैव नागराणां च विस्मयः सम्भवश्चैव कृष्णायां द्रष्टुम्नश्च तस्य चैव ब्रह्मणात् समुपसृत्य व्यासवाक्यप्रचोदिताः द्रौपदीं प्रार्थयन्तस्ते स्वयंवरतिद्रक्षया पाञ्चालानभितो जग्मुर्यत्र कौतूहलान्विता अङ्गारपर्णं निर्जित्य गङ्गाकूले अर्जुनस्तदा सख्यं कृत्वा ततस्तेन तस्मादेव च शुश्रुवे तापत्यमथ वासिष्ठमौर्वं चाख्यानमुत्तमम् भ्रातृभिः सहितः सर्वैः पञ्चालानभितो ययो पञ्चालनगरे चापि लक्ष्यं भित्त्वा धनञ्जयः द्रौपदीं लब्धवानत्र मध्ये सर्वमहीक्षितां भीमसेनार्जुनौ यत्र संरब्धान् पृथिवीपतीन् शल्यकर्णौ च तरसा जितवन्तो महाम्रधे दृष्ट्वा तयोच्च तद्वीर्यं प्रमेयममानुषम् शङ्कमानो पाण्डवास्तान् रामकृष्णो महामती जग्मतुस्तैः समागन्तुं शालां भार्गववेश्मनि पञ्चानामेकपत्नीत्वे विमर्शो द्रुपदस्य च। धन्यवाद। पार्ट 1।